पदेषु धनानि तेषां तेषां यथांसि न ससेदति धर्मवर्गः निवृत्तात्मजवृद्ध्यधारा येषां सदाभ्युदयदा भवते प्रसन्न धर्म्याणि देवि सकलानि सदैव कर्माणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति यत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् भवते प्रसादात् लोकत्रयेऽपि फलदाननुदेवितेन लोकत्रयेऽपि फलदाननुदेवितेन धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवते प्रसादात् लोकत्रयेऽपि फलदाननुदेवितेन दुर्गे